अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्टुप्छन्दः। श्रीलक्ष्मीनारायणो देवता। श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः। नारायणः परं ज्योतिरित्यङ्गुष्ठाभ्यां नमः। नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः। नारायणः परो देव इति मध्यमाभ्यां नमः। नारायणः परं धामेति अनाभिकाभ्यां नमः। नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। नारायणः परं ज्योतिरिति हृदयाय नमः। नारायणः परं ब्रह्मेति शिरसे स्वाहा। नारायणः परो देव इति शिखायै वौषटे। नारायणः परं धामेति कवचाय हुम्। नारायणः परो धर्म इति नेत्राभ्यां वौषट्। विश्वं नारायण इत्यस्त्राय फट्। भूर्भुवः सुवरोऽपिति दिग्बन्धः। अथ ध्यानम्। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजम् शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिम्। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी। तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुम्। तत्रत्यं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गम्। लक्ष्मीनारायणाख्यं सरसिजनगणं सन्ततं चिन्तयामः। अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः। नारायणो देवता। नारायणप्रीत्यर्थे जपे विनियोगः। ॐ नारायणः परं ज्योतिरात्मा। नारायणः परः। नारायणः परं ब्रह्म। नारायण नमोऽस्तु ते। नारायणः परो देवो धाता। नारायणः परः। नारायणः परो धाता। नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं। नारायणः परः। नारायणः परो धर्मो। नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या। नारायणः परः। विश्वन्नारायणः साक्षात्। नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो। नारायण नमोऽस्तु ते। रविर्नारायणस्तेजश्चन्द्रो। नारायणो महः। वह्निर्नारायणः साक्षान्नारायण नमोऽस्तु ते। नारायण उपास्य स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो। नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम्। हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमावेदितानन्तकल्याणगुणवारिधे। नारायण नमस्तेऽस्तु नरकार्णवतारक। जन्ममृत्युजराव्याधिपारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाग। नारायण नमोऽस्तु ते। वेदशास्त्रार्थविज्ञानसाध्यभक्त्येकगोचर। नारायण नमस्तेऽस्तु वामुद्धर भवार्णवात्। नित्यानन्दमहोदारपरात्परजगत्पते। नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय। सर्वभूतात्मभूतात्मन्नारायण नमोऽस्तु ते। पालिताशेषलोकागपुण्यश्रवणकीर्तना। नारायण नमस्तेऽस्तु प्रलयोदकशायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने। नारायण नमस्तेऽस्तु त्वां विना नहि मे गतिः।
धर्मार्थकाममोक्षाख्यपुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः। अथ प्रार्थना। नारायणत्वमेवासिदहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमानानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनम् नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भव सौख्यप्रदो भव त्वन्मया मोहितं विश्वं त्वकैव परिकल्पितम् त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम् यावत् सांसारिको भावो पुनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूणां त्वमग्रणीः दयनीयोपदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव देवा प्रार्थनादशकं चैव मूलाष्टकमतः परम् यः पठेच्छृणुगान्नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतम् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम् जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परम् लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धोपादिकं कुर्यादेतत्सङ्कलितं शुभम् एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत्प्रकाशितम् सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधकेत् सुधीः तस्मात् सर्वप्रयत्नेन साधकेत् गोपयेत् सुधीः यत्रैतत्पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकम् भूतपैशाचवेतालभयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वदा स्तुत्यं गोपयेत् साधकेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इति श्रीनारायणहृदयं सम्पूर्णम्।